हरि ओम मा श्री शुक्ल यजुर्वेद जटापाठः हरि ओम मात्रयम्बकं जजामहे जजामहे त्रयम्बकं त्रयम्बकं जजामहे त्रयम्बकमिति त्र्यम्बकं मा जजामहे सुगन्धिगुं सुगन्धिन् जजामहे जजामहे सुगन्धिं मा सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनगुं सुगन्धिगुं सुगन्धिं पुष्टिवर्धनं मा सुगन्धिमिति सुगन्धिं मा पुष्टिवर्धनमिति पुष्टिवर्धनं मा उर्वारुकमिव बन्धनाद् बन्धना दुर्वारुकमिव वारुकमिव बन्धनात् उर्वारुकमिवेत्युर्वारुकं मा इव बन्धनान् मृत्योर्मृत्योर्बन्धनाद् बन्धना मृत्योः मृत्योर्मुक्षीय मुक्षीय मृत्योर्मृत्यो मुक्षीय मुक्षीय मा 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 मुक्षीय मुक्षीय मा मृतादमृतान्मा मा मृतात् अमृता द्वितीयमृतात् पतिवेदनमित इतः पतिवेदनम् पतिवेदनमितः पतिवेदनमिति पतिवेदनं मा इतो मुक्षीय मुक्षीयेत इतो मुक्षीय मुक्षीय मा मा मुक्षीय मुक्षीय मा मा मुतो मुतो मा मा मुतः अमुत इति अमुतः पौनस्त्वात् पौनस्त्वात् त्वा पुनः पौनस्त्वा पुनरिति पुनः त्वा द्वितीया आदितीयास्त्वा त्वा द्वितीयाः आदितीया रुद्रा रुद्रा आदितीया आदितीया रुद्राः रुद्रा बसवो बसवो रुद्रा रुद्रा बसवः बसवः सगुं सं बसवो बसवः सम समिन्धतामिन्धता गुं सगुं समिन्धतां इन्धतां पुनः पुनरिन्धतामिन्धता पुनः पुनर्ब्रह्मणो ब्रह्मणः पुनः पुनर्ब्रह्मणः ब्रह्मणो वसुनीत ब्रसु ब्रह्मणो वसुनीत वसुनीत ब्रह्मणो ब्रह्मणो वसुनीत वसुनीत जज्ञैर्जज्ञैर्वसुनीत वसुनीत जज्ञैः वसुनीथेति वसुनीथ जज्ञैरिति जज्ञैः घृतेन त्वं त्वं घृतेन घृतेन त्वं त्वं तन् वन् तन् वन् त्वं त्वं तन् वं तन् वं वर्धयस्व वर्धयस्व तन् वन् तन् वं वर्धयस्व वर्धयस्व सत्याः सत्या वर्धयस्व वर्धयस्व सत्याः सत्याः सन्तो सन्तो सत्याः सत्याः सन्तो सन्तो यजमानस्य यजमानस्य सन्तो सन्तो यजमानस्य
जजमानस्य कामाः कामा जजमानस्य जजमानस्य कामाः कामा इति कामाः स नो नः ससनः नः पितेव पितेव नो नः पितेव पितेव सूनवे सूनवे पितेव पितेव सूनवे पितेवेति पिता इव सूनवेऽग्ने सूनवे सूनवेऽग्ने अग्ने सूपायनः सूपायनोऽग्ने सूपायनः सूपायनो भव भव सूपायनः सूपायनो भव सूपायन इति सूपायनः भवेति भव स च सुवानो नः स च सुवा स च सुवानः नः स्वस्ताये स्वस्ताये नो नः स्वस्ताये स्वस्ताय इति स्वस्ताये हरिः ॐ मा